अथैकादशोऽध्यायः मैत्रेय उवाच निशम्य गदतामेवं ऋषीणां धनुषि ध्रुवः सन्ददेस्त्रमुपस्पृश्य यन्नारायणनिर्मितं सन्धीयमान एतस्मिन् मायागुह्यकनिर्मिताः क्षिप्रं विनेशुर्विदुर क्लेशाज्ञानोदये यथा तस्यार्शास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्काः कलहंसवाससः विनिसृता आविविशुर्द्विषद्बलं यथावनं भीमरवाशिकण्डिनः तैस्तिग्मदारैः प्रदने शिलीमुखैः इतस्ततः पुण्यजना उपद्रुताः तमभ्यदावन् कुपिता उदायुधाः सुवर्णमुन्नद्दपणा इवाहयः सतान् पृषत्कैरभिधावतो मृदे निकृत्तबाहूरुशिरोदरोदरान् निनाय लोकं परमर्कमण्डलं व्रजन्ति निर्भिद्ययमूर्ध्वरेतसः तान्हन्यमानानभिवीक्ष्य गुह्यकान् अनागसश्चित्ररथेन भूरिशः औत्थानपादिं कृपया पितामहो मनुर्जगादोपगतः सहर्षिभिः मनुरुवाच अलं वत्सातिरोषेण तमोद्वारेण पाप्मना येन पुण्यजनानेतान् अवधिस्त्वमनागसः नास्मत्कुलोचितं तात कर्मैतत्सद्विगर्हितं वदो यदुपदेवानाम् आरब्धस्ते कृतैनसाम् नन्वे कस्यापराधेन प्रसङ्गाद्बहवो हताः भ्रातुर्वधापि तप्तेन त्वयाङ्गभ्रातृवत्सला नायं मार्गो हि साधूनां ऋषिकेशानुवर्तिनां यदात्मानं पराग्रह्य पशुवद्भूतवैशसं सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्यापदुराराध्यं विष्णोस्तत्परमं पदम् सत्त्वं हरेरनुद्यातः तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवान् अनुशिक्षन् सतां व्रतं तितिक्षया करुणया मैत्र्या च किल जन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवती पुरुषः प्राकृतैर्गुणैः निमुक्तो जीवनिर्मुक्तो ब्रह्मनिर्वाणमृच्छति भूतैः पञ्चभिरारब्धैः योषित्पुरुष एव हि तयोर्व्यवायात् सम्भूतिः योषित्पुरुषयोरिह एवं प्रवर्तते सर्गः स्थितिः संयम एव च गुणव्यतिकराद्राजन् मायया परमात्मनः निमित्तमात्रं तत्रासीन्निर्गुणः पुरुषः शवः व्यक्ताव्यक्तमिदं विश्वं यत्र भ्रमति लोकवत् सखल्विदं भगवान् कालशक्त्या गुणप्रवाहेण विभक्तवीर्यः करोत्यकर्तैव निहन्त्यहन्ता चेष्टाविभुम्नः खलु दुर्विभाव्य सोऽनन्तोऽन्तकरः कालो नादिरादिकृतव्ययः जनं जनेन जनयन् मारयन् मृत्युनान्तकं न वै स्वपक्षोऽस्य विपक्ष एव वा परस्य मृत्योर्विशतः समं प्रजाः तं धावमानमनुधावन्त्यनीशाः यथा रजांस्यनिलं भूतसङ्गाः आयुषोपचयं जन्तोः तथैवोपचयं विभुः उभाभ्यां रहितस्वस्थो दुस्तस्य विदधात्यसौ केचित्कर्म वदन्त्येनं स्वभावमपरे नृप एके कालं परे दैवं पुंसः काममुता परे अव्यक्तस्य प्रमेयस्य नानाशक्त्युदयस्य च न वै चिकीर्षितं तात को वेदातः स्वसम्भवं न चैते पुत्रकभ्रातुः हन्तारोदनदानुगाः विसर्गादानयोस्तात पुंसो दैवं हि कारणं स एव विश्वं सृजति स एवावतिहन्ति च अतापि ह्यनहङ्कारान्नाज्यते गुणकर्मभिः एष भूतानि भूतात्मा भूतेशो भूतभावनः स शक्त्या मायया युक्तः सृजत्यत्ति च पाति च तमेव मृत्युममृतं तात दैवं सर्वात्मनोपेहि जगत्परायणं यस्मै बलिं विश्वसृजो हरन्ति गावो यता वैनसि धामयन्त्रिताः यः पञ्चवर्षो जननीं त्वं विहाय मातुः सपत्न्या वचसा भिन्नमर्म वनं गतस्तपसा प्रत्यगक्षम् आराध्य लेभे मूर्ध्नि पदं त्रिलोक्याः तमेनमङ्गात्मनि मुक्तविग्रहे व्यपाश्रितं निर्गुणमेकमक्षरम् आत्मानमन्विच्य विमुक्तमात्मदृक् यस्मिन्निदं भेदमसत्प्रतीयते
त्वं प्रत्यगात्मनि तदा भगवत्यनन्ते आनन्दमात्रमुपपन्न समस्तशक्तौ भक्तिं विदाय परमां शनकैरविद्या ग्रन्थिं विभेत्स्यसि ममाहमिति प्ररूढं सम्यच्चरोषं भद्रं ते प्रतीपं श्रेयसां परं श्रुतेन भूयसा राजन्नगदेन यथामयम् येनोपसृष्टात् पुरुषाल्लोक उद्विजते भृशं न बुधस्तद्वशं गच्छेदिच्छन्न भयमात्मनः हेलनं गिरिशभ्रातुः धनदस्य त्वया कृतं यज्जग्निवान् पुण्यजनान् भ्रातृघ्ना नित्यमर्षितः तं प्रसादय वत्साशु सन्नत्या प्रश्रयोक्तिभिः न यावन्महतां तेजः कुलं नोऽभिभविष्यति एवं स्वायम्भुवः पौत्रम् अनुशास्य मनुर्ध्रुवम् तेनाभिवन्दितः साकं ऋषिभिः स्वपुरं ययौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे एकादशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा प्रेमिकेन्द्र सद्गुरुमहाराज की जय।